Lakshmi Prajodayat Om Mahadevyai Cha Vidmahe Vishnu Patne Cha Dhimahi Tanna Lakshmi Prajodayat Adihi Om Shanno Mitra Shambharunaha Shanno Bhavatvari Yama Shanna Jindro Brihaspatihi Shanno Vishnu Rurugramaha Namo Brahmane Namaste Vayo Tvameva Pratyaksham Brahmasi Tvameva pratyaksham brahma vadishyami, ritam vadishyami, satyam vadishyami, tanmam avato, tadvaktaram avato, avato mam, avato vaktaram, om shanti shanti shantihi, shikshamya akhyasyamaha, Varnasvaraha Matrabalam Samasantanaha Ityukta Shikshadhyayaha Sahanau Yashaha Sahanau Brahma Vachasam Athatasakum Hitaya Upanishadam Vyakhyasyamaha Panchasvadhikaraneshu Adhilokamadhityotishamadhividyamadhiprajamadhyatmam Tamahasabunghita ityachakshate Athadhilokam Prithivipo urvarupam Dyoruttararupam Akashasandhihi Vayusandhanam Ityadhilokam Athadhityotisham Agnipurvarupam Adityavuttararupam Apasandhihi Vaidyutasandhanam Ityadhijyotisham Athadhividyam Acharyapurvarupam Antevasyuttararupam Vidyasandhihi Pravachanagumsandhanam Ityadhi vidyam Athadhi prajam Mata purva rupam Pitottara rupam Praja samdhihi Prajananagum samdhanam Ityadhi prajam Athadhyatmam Adharahanuh purva rupam Uttarahanuruttara rupam Vak samdhi Sanghanam Vidyam Dhyatmam Ima Mahasabunghita Yeva Veda Mahasabunghita Vyakhyata Veda Sandhirate Prajaya Pashubhihi Brahma Vajjasena Nadyena Suvargena Lokena Yashchanda Samrishabho Vishvarupaha Chandobhyodhyamrita Atsambhava Samendro Medhaya Aspranoto Avritasya Devadharano Bhuyasam Shariram Me Vijarshanam Jikva Me Madhumattama Karna Abhyam Bhuri Vishruvam Brahmanarkoshosi Medhaya Vihitaha Shrutam me gopaya avahanti vitambhana Urvana chiramatmanaha Vasa kumsi mamagava
pasca anna pane ca sarvada tato me shri yamavaha lomasham pashubhis sahasvaha amayanto brahmacharina svaha yasho jane sani svaha shreyan vasya so sani svaha tantva bhaga pravisha nisvaha sama bhaga pravisha svaha tasmin sahasra shakhe nibhagaham tvayi mrje svaha yatha papravadayanti yatha masa aharjaram evam vam brahmacharinaha dhatarayantu sarvata svaha प्रतिवेशोऽसि प्रमाभाति प्रमापद्यस्व भूर्भुवः सुवनिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थीं माहाचमस्य प्रवेदयते महजिति तद्ब्रह्मा स आत्मा अङ्गा अन्यन्या देवताः अयं लोकः भुवजित्यन्तरिक्षम् सुवदित्यसौ लोकः महदित्यादित्यः आदित्येन वाम सर्वे लोका महीयन्ते भूरिति वा अग्निः भुवजिति वायुः सुवदित्यादित्यः महदिति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वारुचः भुवदिति सामानि सुवदिति यजोगुंषि महदिति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुवनित्यमानः सुवदिति व्यानः महनित्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेदा स वेद ब्रह्मा सर्वे एस्मै देवा बलिमा वहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयम् पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुवदिति वायौ सुवदित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्मा पृथिव्यन्तरिक्षं द्योर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो मान उदानः समानः चक्षुश्रोत्रम् मनो वाग् त्वक् चर्म वागुंसग्निस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् पान्तं वा इदकं सर्वम् पान्ते नैव पान्तग्स्पृणोतीति ओमिति ब्रह्मा ओमितीदकं सर्वम् ओमित्येतदनुकृतिः स्म वा
श्रापयेत्याश्रापयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सपुंसन्ति ओमित्यध्वर्युः प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्ष्यन्नाह ब्रह्मोपा आप्नवानीति ब्रह्मैवोपा आप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च क्षमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव कीर्तिपृष्टं गिरेरिव ऊर्ध्वममिन्द्रो वाजिनीव स्ववृतमस्मि द्रविणकुं सवर्चसं सुमेधा अमृतोक्षितः इति त्रिशङ्कोर्वेदानुवचनम् वेदमनोज्याचार्योऽन्ते वासिन मनुषास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातं त्वं माव्यवच्छेत्सि सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं बोध्येन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि ये के चास्मच्छ्रेयागुंसो ब्राह्मणाः तेषां त्वयासनेन प्रस्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिजा देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः अथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षा धर्मकामा स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः येष आदेशः येष उपदेशः येषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शं नो मित्रः शं वरुणः शं नो भवद्वरिजमा
ശംനഇന്ദ്രോ ബൃഹസ്പതിഃ ശംനോ വിഷ്ണുരുഗ്രമഃ നമോ ബ്രഹ്മണേ നമസ്തേ വായോ ത്വമേവ പ്രത്യക്ഷം ബ്രഹ്മാസി ത്വമേവ പ്രത്യക്ഷം ബ്രഹ്മവാദിശം ഋതമവാദിശം സത്യമവാദിശം തന്മാമാവീത് തദ്വക്താരമാവീത് ആവീന്മാം ആവീന്വക്താരം ഓം ശാന്തി ശാന്തി ശാന്തി. ശേഷ്ണോദ്യോ സമവർത്തതാ
पद्यं वो निर्दिशस्त्रोत्राज तचानोकागम अकल्पयन् मेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनयदास्ते धारापुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वानमृत इह भवति नायः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनादं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्यः सम्भूतः पृथौलैरसाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदद्रूपमेति तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नायः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति मेधसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यान् तस्य देवा अशम्भसे लक्ष्मीश्च पद्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मलिहाना अहं मलिहाना सर्वं मलिहाना मृगान भीमः कुजरा गिरिष्टा
Akravanero Atekshidam Tibhuvanani Vishva Paramatraya Tanuva Vradhana Nate Mahitra Manvashnu Vandi Ubhede Vitva Rajasi Prathavya Vishna Devatvam Paramasya Vitse Vichakrame Prathivi Mera Yeta Kshetraya Vishnar Manudeda Sasyam Travada Asya Kera Yajana Saha Urakshitikam Sajari Vajakara Trirdeva Prathivi Mera Yeta Vichakrame Satatya Sammahitva Pravishturastu tapasastravijal Vedakkihyasyastavirasya nama Asa deva apandunayata Vishnur vichakrame Prasumya sabdasamahi